ममात्मसर्वभूतात्म तस्मै श्रीगुरवे नमः अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शनं योगं तस्मै श्रीगुरवे नमः ओं शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तमुपास्महे हरि एवं देवीं वाचमजनीयं ददेवास्तामिश्वरूपाः वशभावदन्तस्थानमन्द्रेशमूर्जं दहानां धेनुर्भागस्पानपसुष्टदैधो अयं मुहूर्तस्तु मुहूर्तः स्तुः ఇక్కడ అక్షంతలు వేసి దండం పెట్టుకోండి ఏతత్ ముహూర్తకాలే సూర్యాదీనాం నవానాం గ్రహాణాం ఏ గ్రహాత్యంత అనుకూల్యతాఫల సిద్ధిరస్తు ఆచమ్య ప్రాణ ఆచమ్య ప్రాణానాచమ్య ఆగితి ఆచమ్య ప్రాణానాచమ్య ఓం కేశవాయ పట్టి ఓం కేశవాయ స్వాహ తాగండి ఓం నారాయణాయ స్వాహ మళ్ళీ ఓం మాధవాయ స్వాహ మళ్ళీ हस्तं प्रक्षाल्य गोविंदाय नमः पक्ववदि ओं केशवाय नमः ओं नारायणाय नमः ओं माधवाय नमः ओं गोविंदाय नमः पक्ववदि ओं गोविंदाय नमः ओं विष्णवे नमः ओं मधुसूदनाय नमः ओं त्रिविक्रमाय नमः ओं गोविंदाय नमः ओं विष्णवे नमः ओं मधुसूदनाय नमः ओं त्रिविक्रमाय नमः ओं वामनाय नमः ओं श्रीधराय नमः ओं ऋषिकेशाय नमः ओं पद्मनाभाय नमः ओं दामोदराय नमः ओं संकर्षणाय नमः ओं वासुदेवाय नमः ओं प्रद्युम्नाय नमः ओं अनिरुद्धाय नमः ओं अधोक्षजाय नमः ओं पुरुषोत्तमाय नमः ओं नारसिंहाय नमः ओं अच्युताय नमः ओं जनार्दनाय नमः उपेन्द्राय नमः ओं हरये नमः ओं श्रीकृष्णाय नमः ओं श्रीकृष्णपरब्रह्मणे नमः ओं यशवो नामरूपाभ्यां या देवी सर्वमङ्गलां तयो संस्मरणाद्भूर्वे सर्वतो जयमङ्गलं लाभस्तेषां जयस्तेषां कुतस्तेषां पराभवः येषामिन्दे वरश्यामो हृदयस्थो जनार्दनः आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्धसाधिके शरण्ये त्र्यम्बके देवी नारायणी नमोस्तुते ओं श्रीलक्ष्मीनारायणाभ्या नमः उमामहेश्वराभ्या नमः ओं वाणी हिरण्यगर्भाभ्या नमः ओं शचीपुरन्दराभ्या नमः वरुन्धति वसिष्ठाभ्या नमः ओं श्री सीतारामाभ्या नमः ओं मातापितृभ्यो नमः ओं सर्वेभ्यो महाजनेभ्यो ब्राह्मणेभ्यो नमो नमः अक्षन्तु सर्वेभ्यो महाजनेभ्यो ब्राह्मणेभ्यो नमो नमः ओं उत्तिष्ठन्तबोधविषादाः अक्षन्तल्नि इट वासं चूसि वेनक्कि तीसुकोंडि ओं उत्तिष्ठन्तबोधविषादाः एते भुविबारकाः ये तेषां विरोधेन ब्रह्मकर्मसमारभेत् प्राणानायम्या गायत्री चन्दः जपे विनियोगः शृङ्गरवेल् वर्णवेल्तो संपूर्ण पట్టుకొని పాదకి చెప్తూ ఉండండి वं भूः वं भुवः वं सुवः वं महः वं जनः वं तपः भोगुं सत्यं दच्छर्वतरवरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् वं मापो ज्योतिर्संवृतं ब्रह्म भूर्भुवस्सवरो ओं వదిలిపెట్టండి హస్తం ప్రక్షాళ్య ఒకసారి చేయి దుడుచుకోండి हस्तं प्रक्षाल्य मम उपात दुर्दक्षे धार श्री परमेश्वरमुद्दिश्य श्री परमेश्वरप्रीत्यर्थं शुभाभ्यां शुभे शोभनमुहूर्ते श्री महाविष्णोराज्ञाय प्रवर्धमानस्य अद्य ब्राह्मणः द्वितीयपरार्धे श्वेताहवरः कलिपे वैवस्वन्मन्दरे कलियुगे प्रथमपादे जम्बोद्भीपे भरतवर्षे भरतखण्डे मेरोर्दक्षिणदिग्भागे श्रीशैलस्य ईशान्यप्रदेशे कृष्णा गोदावरी मध्यप्रदेशे श्री अस्मिन् वर्तमानेन व्यवहारिकचन्द्रमानेन श्री विश्वावसुनाम संवत्सरे दक्षिणायने हेमंत ऋतु मार्गशिरमासे कृष्णपक्षे शुभवासरे कृष्णमहार्षगोत्रोद्भवस्य धर्मपुरी रवीन्द्र नामधेयस्य धर्मपत्नी संध्याराणी नामधेयस्य अनिरुद्ध नामधेयस्य सह कुटुंबस्य చెప్పండి अस्माकं मम सह कुटुंबानां क्षेम स्थैर्य धैर्य वीर्य विजय अभय आयुः आरोग्य अष्ट ऐश्वर्य अभिवृद्धि सिद्ध्यर्थं धर्मार्थ काममोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थं मम जन्म नक्षत्र नाम नक्षत्र जन्म राशि नाम राशि जन्म लग्न नाम लग्न दुष्टग्रह दोष पीड़ परिहार शुभ फल सिद्ध्यर्थं मम ग्रहादि दोष पीड़ निवारणार्थं शत्रुपरायण दोष पीड़ निवारणार्थं धनकनक वस्तुवाहन प्राप्त्यर्थं व्यापार अभिवृद्धि सिद्ध्यर्थं नष्टद्रव्ये नष्टराज्ये
प्राप्ति द्वारा नूतन द्रव्य नूतन राजा प्रसाद सिद्ध्यर्थम सर्वतो वास्तुपुरुष देवता परिपूर्णता अनुग्रह सिद्ध्यर्थम लक्ष्मीदेवी परिपूर्णता अनुग्रह सिद्ध्यर्थम महागणाधिपति देवता सहित आदित्यादि नवग्रह देवता परिपूर्णता शुभ एकास्थान फल सिद्ध्यर्थम मम नूतन गृह निर्माण समये निर्माण संपूर्णता सांख्यता फल सिद्ध्यर्थम वास्तुपुरुष देवता पूजां अहं करिष्ये तदंग महागणाधिपति देवता सहित आदित्यादि नवग्रह देवता पूजां सहित नूतन द्वारा प्रतिष्ठा पूजां अहं करिष्ये यजमानस्य वास्तुपुरुष देवता द्वार प्रतिष्ठा पूजां च करिष्ये तदंगकलशाराधनं करिष्ये तदंगकलशाराधनं करिष्ये ओम कलशस्य मुखे विष्णुः कंठे रुद्रस्तमाश्रितः ओम कलशस्य मुखे विष्णुः कंठे रुद्रस्तमाश्रितः मूले तत्र स्थितो ब्रह्म मध्ये ओम कलशस्य मुखे विष्णुः कंठे रुद्रस्तमाश्रितः मूले तत्र स्थितो ब्रह्म मध्ये मातृगणास्पदः उक्षौ सागरः सर्वे सप्तति भावसुन्दरः ऋग्वेदो यजुर्वेदो सामवेदो अधर्वणः अंगैच्छदयिता सर्वे कलशाम्बुसमाश्रितः अंगैच्छदयिता सर्वे कलशाम्बुसमाश्रितः ओम आकलशे एषु धावदीप वित्रे परिशिच्यते उग्धैर्यज्ञेषु वर्धते चम्बुपैन चेयि ओम आकलशे एषु धावदेव वित्रे परिशिच्यते उग्धैर्यज्ञेषु वर्धते आपो वायुधकं सर्वं विश्वभूतान्यापः प्राणव अपः पशव आपूर्णमापोमृत मापः सम्राडापो विराडापस्वराडापो हच्छन्दागुष्वापो ज्योतिगुष्वापो उजोगुष्वापो सत्यमापो सर्वदेवतापो भूर्भुवस्वराप ओम चैदियंడి ओम गंगे जयमुने जयवे कृष्णा गोदावरी नर्मदे सिंधु कावेरी जलस्मिन् सन्निधिं कुरु मूడు సార్లు ओम गंगे जयमुने जयवे कृष्णा गोदावरी नर्मदे सिंधु कावेरी जलस्मिन् सन्निधिं कुरु अयां दशि वास्तुपुरुष देवता पूजार्थम तमलबागुतोनी ఇక్కడ పూజా ద్రవ్యాల పైన అన్నిటిపైన నీళ్ళు చల్లండి అయాం దశి వాస్తుపురుష దేవత పూజార్థం మమ దుర్దక్షయకారకః కలశోదకేనాదేవ మీ పైన చల్లుకోండి पूजा द्रव्यानि संप्रोक्ष देवं संप्रोक्ष देवं आत्मानं च संप्रोक्ष ओम घम गणपतये नमः ఒకసారి గణపతి దగ్గర చేతులు పెట్టండి ओम असुनेते पररस्माचु घोपनः प्राणिमहनो देहि भोगं जोक्पश्येम सूर्यमुच्चरं तमनमदेमरया आनस्वस्तिः अमृतवै प्राणाः अमृतमापः प्राणानेव यदास्तन्मुपक्वयते स्थिरो भव वरधो भव सुमुखो भव सुप्रसन्नो भव स्थिरासनं कुरु కంటికద్దుకోండి ఓం గం గణపతయే నమః ఒకసారి గణపతికి నమస్కారం చేసుకోండి ओम गणानां गणपतिं भवामहे कविं कवीनाभमष्टपुस्तकं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नोतभिस्सेदसादनं श्रीमहागणाधिपतिदेवताभ्यो नमः प्रार्थनापूर्वक नमस्कारान् समर्पयामि काय गोटी ग्लास सर सर ओम अबोहिष्टाम यो भुवस्थानपूर्तिसाधनः महीरनाय चक्षुषे यो वश्यवतमोर्सः तस्य भाजयते हनः उषतीरपमातरः तस्मा अरङ्गमामवो यस्य क्षया जन्मद आभोजनय धातुमः श्रीमहागणाधिपतिदेवताभ्यो नमः शुद्धोदकस्नानं तदङ्ग फलोदकस्नानं समर्पयामि विष्णु यामदेवाः भद्रं पश्येमाक्षपर्यजत्राः तिरैरङ्गैर्दुष्टभागं स्वस्तनोभिः व्यशेमदेवहितं यधायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः